अथ चतुर्थकाण्डे चतुर्थप्रश्नः प्रारम्भः। रश्मिरशिक्षया यत्त्वा क्षयम् जन्म प्रेतिरसि धर्मा यत्त्वा धर्मम् जन्मान्वितिरसि दिवे त्वा दिवम् जन्म सन्धिरस्यन्तरिक्षायत्त्वान्तरिक्षम् जन्म प्रतिधिरसि पृथिव्ये त्वा पृथिवीम् जन्म विष्टम्भोऽसि वृष्ट्ये त्वा वृष्टिम् जन्म प्रवास्यन्ये त्वा हर्जन्मानुवासि रात्रिये त्वा रात्रिम् जन्मोऽसि गसि वसुभ्यस्तामसो न्न प्रकेतोऽसि रुद्रेभ्यस्त्वा रुद्रान्यन्वसुधीतिरस्यादित्येभ्यस्त्वादित्यान्यन्वौजोऽसि पितृभ्यस्त्वा पितृन्यन्वतन्दुरसि प्रजाभ्यस्त्वा प्रजान्वृतनाषाढसि पशुभ्यस्त्वा पशोऽन्यन्व एव दस्योषधेभ्यस्तोषधेऽर्जन्वाभिजिरसि युक्तग्रावेन्द्राय त्वेन्द्रम् जन्वाधिपतिरसि प्राणाय त्वा प्राणम् जन्मयन्तास्य पानाय त्वा पानम् जन्म सपुंसत्त्वासि चक्षुषे त्वा चक्षुर्जन्म वयोधासि श्रोत्राय त्वा श्रोत्रम् जन्म त्रिवृदसि प्रवृदसि संवृदसि विवृदसि संरोहासि निरोहासि प्ररोहास्य नरोहासि वसुकोऽसि वेषश्रिरसि वस्यष्टिरसि ज्ञसि प्राचीदिक्वसमस्ते देवाधिपतयोर्निरहेतीनाम् प्रति दत्ता त्रिवृत्तास्तामपृथिव्याश्रयत्वाच्यमुख्यमव्यपयत्स्वभ्रातरन्तरागुंसामप्रतिष्ठित्ति विराडसिदक्षिणादिकृत्तास्ते देवाधिपतयेतीनाम् प्रति दत्ता पञ्चदशस्त्वास्तामपृथिव्याश्रयतु प्रमुखमुख्यमव्यधयस्वप्नादुरर्चामप्रतिष्ठित्ते सम्राडसि प्रदे ीतिकादित्यास्ते देवाधिपतयः सोमो हेतीनाम् प्रति दत्ता सप्तदशस्त्वास्तोमपृथिव्याश्रयतु मरुत्पदीयमुत्थमव्यजयस्वप्नातु वै रूपमोसामप्रतिष्ठित्यैश्वराडस्विनेश्चेदिश्रयते देवाधिपतयो वरुणो हेतीनाम् प्रति दत्तैकविपुंसस्वास्तोमपृथिव्याश्रयतु निष्केवल्यमुत्थमव्यजयस्वप्नातु वै राजगोसामप्रतिष्ठित्याधिपत्यसि मरुतस्ते देवाधिपतयो बृहस्पतिहेतीनाम् प्रति धत्ता तृणवत्रयस्त्रिपुंसो त्वा स्तोमो पृथिव्याश्रयताम् वैश्वदेवाग्निमारुते बुद्धे अव्यथयन्ते स्तप्नेताकुंसाक्वरैवते सामने प्रतिष्ठित्या अन्तरिक्षायर्षयस्त्वा प्रथमजा देवेषु दिवो मात्रया वरिणा प्रथन्तु विधत्ता छायमधिपतिश्चते संविधानानाकस्य पृष्ठे सुवर्गे लोके यजमानम् च साधयन्तु। अयम् पुरोहरिकेशस्सूर्यरश्मिस्तस्य रथगुप्तस्य रथो याश्च सेनानिग्रामन्योपुञ्जगस्थलाचरतो यातु धाना हेते रक्षाकुञ्जप्रहेतिरयम् दक्षिणा विश्वकर्मा तस्य रथस्वनश्च रथे जत्रस्य सेनानिग्रामन्यो मेनकाचरसो दङ्क्ष्णवः पशवो हेतिपौरुषेयावधप्रहेतिरयम् पश्चात् विश्वम् विधास्तस्य रथप्रदश्चासमरथश्च सेनानिग्रामण्योः क्रम्लोचन्ते चानम्लोचन्ते चासो सर्पाहेतुर्व्याघ्राप्रहेतुरेमुत्तरात् संयत्नस्य सेनजित्यसुषेणश्च सेनानिग्रामण्यो विश्वादे च कृताजे चाप्सरसा पापो हेतुर्वादप्रहेतुरेमुपर्यर्वात्मसस्तस्य तार्क्षस्तारिष्टनेमश्च सेनानिग्रामण्या पूर्वशीत पूर्वजित्यश्चाप्सरसो विद्युद्धेतरवस्थो ृणयन्तदेन् विश्वायश्च भार्वेष्टिकम् भोजम् भेदधाम् न्यायोऽस्त्वा सदने साधयाम्यवतच्छायान्नमः समुद्राय नमः समुद्रस्य चक्षसे परमेष्ठेत्वा साधयतु दिवः पृष्ठे विलस्वदेम् बृहस्वदेम् विभोमदेम् प्रभोमदेम् परिभोमदेम् दिवम् यच्छदिवन्द्रगुणदिवम् वायुगुम् सेर्विश्वस्मै प्राणाय पानाय व्यानाय दानाय प्रतिष्ठाय चरित्राय सूर्य स्वाभिपातु मह्या स्वस्या शक्तिशासन्तमे नदया देवतयाङ्गिरस्मत्प्रवादीता प्रोधदश्वानयवसे विश्यनयदा महः संवरणाद्यस्थात्
पादस्य वातो अनुवाति शोचिरधस्मते व्रजनम् कृष्णमस्ति अग्निर्मूर्धादिवक्कगत्पदे पृथिव्या अयम् अपागुमरेतागुंसि जन्मति त्वावग्ने पुष्करादध्यथर्वा निरमन्थत मूर्धा विश्वस्य वाघतः अयमग्निः सहस्रिणो वाजस्य शतिनस्पतिः मूर्धा कवीरवीणाम् भो यज्ञस्य रजतस्य नेता यत्राणि युद्धस्य च शिवाभिः दिवि मोर्धानन्दरिषेषु वर्षान् निष्पावत्ने जगृषे हव्यवाहम् अभोज्ञस्वमिधा जनानाम् प्रतिधेनुविवाहिते मुषासम् यस्वायिव प्रवया मध्यहाना प्रभानवस्य श्रुतेनाकलक्ष अवजामकवये मेऽध्यायवचो वन्दारुषभाय वृष्णे ष्टिरामसोमर्गञ्जमस्रे गोपालदृष्टयागुरुरज्ञस्वलक्षस्वविदायम्यसेपादिभरतेभ्यश्रुजिमग्ने अङ्गिरसोपहितमन्वरिन्दम् चि श्रियाणम् वने वने सजायिषय मध्यमानः सह महत्वा माहुस्साहसस्पुत्रमङ्गिरः यज्ञस्य केतुम् प्रथमम् पुरोहितमग्निर्नरस्त्रिषदस्तेऽन्विन्दते इन्द्रेण देवैः सरसहंसपरिहिषिधन्यहोता यजथाय सुक्रतो वाञ्चित्रश्रवस्तमहवन्दे विक्षुजन्तवः सोऽतिष्के शुम्भप्रियाग्ने हव्यायवोभवे सखायस्वम्बस्वन्यञ्जविषग्रस्वामञ्चाग्नये अनुषिष्ठा यक्षुदीनामोज्जोनत्रे सहस्वते सकंसमित्युवते षण्णग्ने विश्वान्यर्या ृहस्पदे समिध्यते स नोमसोऽन्याफल येनावो अग्निर्नमसोऽर्जोपादमाहुवे वीर्यञ्जतिष्ठमरतिग्रस्वत्थनम् विश्वस्य दोतमृतम् स योजते वरुषो विश्वभोजसा सदत्रवत्स्वाहुत सुब्रह्मा यज्ञसुषमीवसोनाम् देवगोराधोजनानाम् उदस्य सोचरस्तादाजिह्वास्य निमिषः उद्धोवासो हरुषासो दिविस्तुजस्तमग्निविन्धते नरः अग्नेवाजस्य गोमत ईशानः सहसो यः अस्मेधेहि जातवेदो महिश्रवः सरितानो वसुष्करिरग्निरेणेऽन्योऽस्मभ्यम् पूर्वणे कदीदिः क्षपो राजन्मगत्मनाग्नेवस्तोरुतोषतः सदिग्मजम्भरक्षसोदः प्रदि आदेग्नैधीमयद्विमन्तम् देवाचरम् यद्धस्यादेपनीयसि समिद्धेदैतज्ञवीषक्रस्तोदृभ्याभर आदेष्णर्धाविशुक्रस्य ज्योतिषस्पदे सुश्चन्द्रदस्मविष्पदे हव्यवाक्तुभ्यमोहोयदैशक्रस्तोदृभ्याभर द्वेषश्चन्द्रसप्षोदर्वी श्रेणीष आसने उत न उत्पगोर्या उक्षेषु शोधस्पदैशक्रस्तोदृभ्याभर अग्नेतमध्याश्वन्नस्तोमयि कृतम् न भद्रगो हृदिस्पृशम् मध्यामादवोहैः अधाह्यग्ने कृतोर्भद्रस्य लक्षस्य साधोः रथीर्रसस्य बृहतो बभूत माभिष्टे अद्यगेर्भिर्कृणन्दाग्नेदाशेमा प्रदे दिवो नस्तनयन्ति सुष्माः येभिर्नो अर्कैर्भवानो अर्वान् सुवर्णज्योतिः अग्ने विश्वेभिः सुमनानेकैः अग्निगोहातारम् मन्येदास्वन्दम् वसो सोनगोसहसो जातवेदसम् विप्रन्न जातवेदसम् यूर्धयास्वत्थरो देवो देवाच्यागृपा घृतस्य विभ्राष्टिमनुशुक्रशोजुषाजिह्वानस्य सर्पिषः अग्ने त्वन्नवन्तवः उदत्राता शिवो भवरोच्छः त्वन्द्वाशोजिष्ठदीदिवः सुन्नाय नो नमेमहे सखिभ्यः असरज्ञर्वधुश्रवाः अच्छानक्षत्यमत्तमारहिन्दाः इन्द्राग्निभ्यान्द्वासयुजायुजायनज्म्याघाराभ्याम् चेदसा वृत्तसौख्येभिस्त्वमेभिश्चन्दोभिरयैकोषाय स जातानाम् मध्यमस्थेयाय मयात्वासयुजायुजायनज्म्यम् बादुलानि धग्निरफलयन्ति मेघयन्ति वर्षयन्ति च पुनीकानामासि प्रजापतिना त्वा विश्वाभिद्धेभिरुपदधामि पृथिव्युपरमन्वेन विष्टामनुष्यास्ते प्रवत्ये सा मे शर्मधर्मधास्त्वरिद्योरन्तरिक्षम् ब्रह्मणा विष्टामृतस्य गोप्तारो वायुर्यत्वस्यान्तामहम् प्रवत्ये सा मे शर्मधर्मधास्तद्योरपराजितामृतेन विष्टादित्यास्य गोप्तारस्तूर्योऽभियत्वस्यान्तामहम् प्रवत्ये सा मे शर्मधर्मधास्तु
पुनःस्पतिश्वासादयितुम् पृथिव्या पृष्ठे ज्योतिष्मदेम् विश्वस्मै प्राणाय पानाय विश्वम् ज्योतिर्यच्छाग्निस्तेऽधिपतिर्विश्वकर्मात्मासादन्तरिक्षस्य पृष्ठे ज्योतिष्मदेम् विश्वस्मै प्राणाय पानाय विश्वम् ज्योतिर्यच्छ वायुस्तेऽधिपतिप्रजापतिश्वासादयितु दिवः पृष्ठे ज्योतिष्मदेम् विश्वस्मै प्राणाय पानाय विश्वम् ज्योतिर्यच्छ परमेष्ठीतेऽधिपतिपुरावदसनिरस्य भ्रसनिरसि विद्युत्सनिरसि स्थलयत्नसनिरसि वृष्टिसनिरस्यज्ञेर्यान्यसि देवानामज्ञेयान्यसि वायोर्यान्यसि देवानाम् वायोयान्यस्यन्तरिक्षस्य यान्यसि देवानामन्तरिक्षयान्यस्यन्तरिक्षमस्यन्तरिक्षायत्वासनिलायत्वा सन्निकायत्वा सतीकायत्वा केतायत्वा प्रचेतसे त्वा विवस्पते त्वा दिवस्त्वा ज्योतिषादित्येभ्यः स्पर्चे त्वा रुचे त्वा द्युते त्वा भासे त्वा ज्योतिषे भूयस्कृतशिवरिवस्कृतशि प्राच्यस्योर्ध्वास्यन्तरिक्षसदस्यन्तरिक्षेऽसीदात्सुषदशिष्येन सदसि गृध्रसदसि सुपर्ण सदसि नाक सदसि पृथिव्यास्त्वात्त्रिविणे साधयाम्यन्तरिक्षस्य त्वात्त्रिविणे साधयामि दिवस्त्वात्त्रिविणे साधयामि दिशान् त्वात्त्रिविणे साधयामि त्रिविणोदान् त्वात्त्रिविणे साधयामि प्राणम् मे बाह्य वानम् मे बाह्य ज्ञानम् मे बाह्यायुम् मे बाहि विश्वायुम् मे बाहि सर्वायुम् मे ेहि स गौरभावहि पाञ्चजन्ये शुक्येऽध्यज्ञेया वा अया वा हे वा ओमा सप्तस्वकरसुमेघः अग्निना विश्वासात् शौर्येण स्वराट् कृत्वा शचीपतिदृषभेण त्वष्टादित्येन मघवान् दक्षिणया सुवर्गो मन्युना वृत्रः सौहार्द्येन तनोधाः पृथिव्या तनोदृग्भिरन्नादोषकारेण तस्याम्नातनोपाभिराजात् ज्योतिष्मान् ब्रह्मणा सोमपागोभिर्यज्ञन्दाधारक्षत्रेण मनुष्यानुश्वेन चरथेन च वज्रभिप्रभसंवत्सरेण वयोस्तपसानाधृष्टसौर्यस्वन्तनोभिः प्रजापतिर्मनसान्धोच्छेदो दाता दीक्षायागम् सविता वृत्ताम् पूषा सोमक्रेण्याम् वरुण उपनद्दासुर क्रियमाणामित्र क्रीतस्य विविष्टहासादितो नरन्धिषः प्रोह्यमानाधिपतिरागतः प्रजापति प्रणीयमानाग्निराज्ञी त्रैबृहस्पतिराज्ञी प्रणीयमान इन्द्राः वृत्तानेति तिरासादितो विष्णुरुपावः ह्रियमाणो सर्वोपोक्तोऽयमाभिषदोपोदपाधूयमानो यः पूयमानो मित्रः क्षीरश्रेर्मन्धेश्रीर्वैश्वदेव उन्नीतो रुद्राहुतो वायुरावृतो रुचक्षाः प्रतिक्षातो मक्षागतः पितृणान्नाराशकुंसोऽसुरात्तस्रिन्दरवभृथमव प्रयन् सर्वत्रावगतः सर्यप्रप्लुतः स्वरदृजम् गतः कृत्तिका नक्षत्रमग्निर्देवताग्नेरजस्त प्रजापते धातुः सोमस्य चेत्त्वा रचयत्वा द्युते त्वा भासे त्वा ज्योतिषे त्वा रोहिणी नक्षत्रम् प्रजापतिर्देवता मृगशीर्षम् नक्षत्रकौ सोमो देवतार्त्रा नक्षत्रकौ रुत्रो देवता पुनर्वसो नक्षत्रमदिर्देवता दिश्यो नक्षत्रम् बृहस्पतिर्देवता श्लेषा नक्षत्रकौ सर्पा देवता मघा नक्षत्रम् वितरो देवता फल्गुने नक्षत्रमल्यमा देवता फल्गुने नक्षत्रम् भगो देवता हस्तो नक्षत्रगुं सविता देवता चित्रा नक्षत्रमिन्द्रो देवता स्वाति नक्षत्रम् वायुर्देवता विशाखे नक्षत्रमिन्द्राग्नि देवता नो राधा नक्षत्रम् मित्रो देवता रोहिणी नक्षत्रमिन्द्रो देवता विचृतौ नक्षत्रम् मितरो देवता शाढा नक्षत्रमापो देवता शाढा नक्षत्रम् विश्वे देवा देवता श्रोणा नक्षत्रम् विष्णुर्देवता श्रविष्ठा नक्षत्रम् मुखवो देवता शतभिषम् नक्षत्रमिन्द्रो देवता प्रोष्ठपदा नक्षत्रमजयकपाद्देवता प्रोष्ठपदा नक्षत्रमहि बुद्धियो देवता रेवते नक्षत्रम् भूषा देवता स्वैरो नक्षत्रमश्वो देवता बभरणेर्नक्षत्रयो देवता पूर्णा पश्चाद्यते देवादधो
मधुश्च माधवश्च वासन्दिका वृतो शुक्रश्च शुचिश्च ग्रैष्मा वृतो नभश्च नभस्यश्च वारुषिका वृतो इषश्चाद्यश्च शारदा वृतो सहस्र सहस्रश्च हैमन्तिका वृतो तपश्च तपस्यश्च शैशिरा वृतो अग्नेरन्तश्लेषोऽधिकल्पेतान्या वा पृथिवी कल्पन्तामा भवोषधे कल्पन्तामग्नयः प्रथन्नमध्यैक्षाय संवृतायेऽग्नयः समसोऽन्तराद्या वा पृथिवी शैशिरा वृतो अभिकल्पमाना इन्द्रमिव देवा अभिसंविशन्तु संयक्ष प्रचेताश्चाग्नेः सोमस्य सूर्यस्योग्राज भीमा च पितृणान्यमस्येन्द्रस्य ध्रुवा च पृथिवी च देवस्य स पितुर्मरुताम् वरुणस्य धर्त्रे च धरित्रे च मित्रावरुणयोर्मित्रस्य धातुप्राजी च प्रतीजी च वसूनागो रुद्राणामादित्यानाम् तेऽधिपतयस्तेभ्यो नमस्ते नामृणयन्तु देयम् विष्मायश्च नोत्रे चिदम् भोजम् भेदधामि सहस्रस्य प्रमासि सहस्रस्य प्रतिमासि सहस्रस्य विमासि सहस्रस्योन्मासि सहस्रासि सहस्राय त्रयमामे अग्नयिष्टगाधेनवः सन्त्वेकाच शतम् च सहस्रम् चायुतम् च नियुतम् च प्रयुतम् चात्मदम् जन्यत्पदम् च समुद्रश्च मध्यम् चान्तश्च परार्थश्चेमामे अग्नयिष्टगाधेनवः सन्तु षष्टिः सहस्रमयुतमक्षीयमाणार्थस्थास्थर्ता वृथा कृतश्च्युतो बुधश्चुतबोध्यस्वदेस्वधाविनीस्तामे अग्नयिष्टगाधेनवः सन्तु विराजो नाम कामदुघामुद्रामुष्मिन् लोके समिद्दिशामाशयानः स्ववर्विन्मधोरतो माधवः पात्वस्मान् अग्निर्देवो दुष्टरे दुरदाभ्य इदम् शत्रुगो रक्षतु पात्वस्मान् रथन्तरगो सामभिपात्वस्मान् गायत्री छन्दसाम् विश्वरूपा त्रिरुन्नाविष्टयास्तोमोहन्नागो समुद्रो वात इदमोज पिबर्तु उग्रादिशामभिवो दर्वयोधा शुचिः शुक्रे अन्योजसीनाः इन्द्राधिपदप्यभृतादतो नोमहि क्षत्रम् विश्वतो धारयेदम् बृहत्सामक्षत्रभृद्वद्धवष्णियम् दृष्टुभोजश्रुभितमुक्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदम् वातेन सकरेण रक्ष प्राजीदिशागो सह इषा इषस्पदे विश्वे देवा प्रावृषान्नागो सुपर्वती इदम् क्षत्रम् दुष्टरमस्मोजोनादृष्टगो सहस्रियगो सहस्वत मेलोके सामन्यदच्छके मजगत्येनम् विक्ष्वावेशयामः विश्वे देवाः सप्तदशेन वर्च इदम् क्षत्रगंसलिलवादमुग्रम् धर्त्री दिशाम् क्षत्रमिदम् दाधारो वस्ताशानाम् मित्रवधस्त्वजः मित्रावरुणा शरदान्नाम् चिकिट्नो अस्मै राष्ट्राय महि शर्म यच्छदम् ऐराजे सामन्नधिमे मनीषानुष्टुभा सम्भृतम् वीर्यगोसः इदम् क्षत्रम् मित्रवदार्द्रदान मित्रावरुणा रक्षतमाधिपत्यैः सम्राट् दिशागम् सहसाम् मे सहस्वत्युर्दुरुहे मन्ताविष्ठया नप्यवर्तु अवस्युवादा बृहतेर्न शक्वरेरिमम् यज्ञमवन्तु न घृताचीः सुमर्वदे सुदृघा नः पयस्वदे दिशाम् देव्यवतु न घृताचीः तम् गोपाः पुर एतोदपश्चात् बृहस्पते याम्याम् दिवाचम् ऊर्ध्वा दिशागौरन्धिराशौषधेनागौ संवत्सरेण सवितानो अह्नाम् ेवत्सामादिच्छन्दा उच्छन्दो जातशत्रुस्यो नानोऽस्तु स्तोमत्रयस्त्रिगुंशे भुवनस्य पत्निविवस्मृत्राते अभिनो गृणाहि श्रुतवदेशपितराधिपत्ये पयस्वदेरन्दिराशानोऽस्तु श्रुवादिशाम् विष्णुमत्यघोरास्येशाना सहसो यामनोता बृहस्पदर्मादरिष्वोतवायुस्वन्धुवानावाता अभिनो गृणन्तु ष्टम्बोधिवो धरणपृथिव्या अस्येषा न जगत विष्णुपत्नी विश्वविदाशेन्द्रियसुभूतिशिवानो अस्तदितिरुपस्थे ऐश्वानरो न भूत्या पृष्ठो दिव्यरुणोद्यानुमतिरन्वितनुमते त्वङ्गयानश्चित्र आभुवत्वाद्ययङ्गे इति चतुर्थकाण्डे चतुर्थः प्रश्नः समाप्तः।